अथ श्री पार्वती अष्टोत्तर शतनामावलिः। ॐ पार्वतीयै नमः। ॐ महादेव्यै नमः। ॐ जगन्मात्रे नमः। ॐ सरस्वत्यै नमः। ॐ चण्डिकायै नमः। ॐ लोकजनन्यायै नमः। ॐ सर्वदेवादिदेवतायै नमः। ॐ शिवदूत्यै नमः। ॐ विशालाक्ष्यै नमः। ॐ चामुण्डायै नमः। ॐ विष्णुसोदार्यै नमः। ॐ चित्कलायै नमः। ॐ चिन्मयाकारायै नमः। ॐ महिषासुरमर्दनायै नमः। ॐ कात्यायन्यै नमः। ॐ कालरूपायै नमः। ॐ गौरीयै नमः। ॐ परमायै नमः। ॐ ईशायै नमः। ॐ नागेन्द्रतनयै नमः। ॐ रौद्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ तपस्विन्यै नमः। ॐ गिरिजायै नमः। ॐ मेनक आत्मजायै नमः। ॐ भवान्यै नमः। ॐ जनस्थानायै नमः। ॐ वीरपत्न्यायै नमः। ॐ विरूपाक्ष्यै नमः। ॐ वीराराधितयै नमः। ॐ हेमाभाषायै नमः। ॐ सृष्टिरूपायै नमः। ॐ सृष्टिसंहारकरण्यै नमः। ॐ मातृकायै नमः। ॐ महागौर्यै नमः। ॐ रामायै नमः। ॐ रमायै नमः। ॐ शुचिस्मितयै नमः। ॐ ब्रह्मस्वरूपिण्यै नमः। ॐ राजलक्ष्म्यै नमः। ॐ शिवप्रियायै नमः। ॐ नारायण्यै नमः। ॐ महाशक्त्यै नमः। ॐ नवोदययै नमः। ॐ भाग्यदायिन्यै नमः। ॐ अन्नपूर्णायै नमः। ॐ सदानन्दायै नमः। ॐ यौवनायै नमः। ॐ मोहिन्यै नमः। ॐ सत्यै नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ सर्वाण्यै नमः। ॐ देवमात्रे नमः। ॐ त्रिलोचन्यै नमः। ॐ ब्रह्मण्यै नमः। ॐ वैष्णव्यै नमः। ॐ अज्ञानशुद्ध्यै नमः। ॐ ज्ञानगम्यायै नमः। ॐ नित्यायै नमः। ॐ नित्यस्वरूपिण्यै नमः। ॐ कमलायै नमः। ॐ कमलाकारायै नमः। ॐ रक्तवर्णायै नमः। ॐ कलानिधायै नमः। ॐ मधुप्रियायै नमः। ॐ कल्याण्यै नमः। ॐ करुणायै नमः। ॐ हरवः समायुक्तमुक्तमोक्षपरायण्यै नमः। ॐ धराधाराभवायै नमः। ॐ मुक्तायै नमः। ॐ वरमन्त्रायै नमः। ॐ सम्भव्यै नमः। ॐ प्रणवत्मिकायै नमः। ॐ श्रीमहागौर्यै नमः। ॐ रामजानयै नमः। ॐ यौवनाकारायै नमः। ॐ परमेशप्रियायै नमः। ॐ परायै नमः। ॐ पुष्पिन्यै नमः। ॐ पुष्पकारायै नमः। ॐ पुरुषार्थप्रदायिन्यै नमः। ॐ महारूपायै नमः। ॐ महारौद्र्यै नमः। ॐ कामाक्ष्यै नमः। ॐ वामदेव्यै नमः। ॐ वरदायै नमः। ॐ वरयन्त्रायै नमः। ॐ काराप्रदायै नमः। ॐ कल्याण्यै नमः। ॐ वाग्भव्यै नमः। ॐ देव्यै नमः। ॐ क्लीं कारुण्यै नमः। ॐ संविधेयै नमः। ॐ ईश्वर्यै नमः। ॐ ह्रीङ्कारं बीजायै नमः। ॐ भयनाशिन्यै नमः। ॐ वाग्देव्यै नमः। ॐ वचनायै नमः। ॐ वाराह्यै नमः। ॐ विश्वतोषिण्यै नमः। ॐ वर्धनेयै नमः। ॐ विशालाक्ष्यै नमः। ॐ कुलसम्पत्प्रदायिन्यै नमः। ॐ अरथधुक्क्षेत्रदक्षायै नमः। ॐ अम्बायै नमः। ॐ निखिलायोगिन्यै नमः। ॐ सदापुरास्थायिन्यै नमः। ॐ तरोर्मुलातलङ्गथयै नमः। ॐ श्रीपार्वत्यै नमः। अथ श्री शिव अष्टोत्तर शतनामावलिः। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणिने नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ सितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ स्वरमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमलोचनाय नमः। ॐ सूर्यलोचनाय नमः। ॐ अग्निलोचनाय नमः। ॐ हविर्यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्विने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमथाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ अहिरबुध्न्याय नमः। ॐ दिगंबराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरशवे नमः। ॐ अजपाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ प्रभवे नमः। ॐ पूषदन्तभिदे नमः। ॐ अभ्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। ॐ श्री साम्ब सदाशिवाय नमः। इति शाक्त प्रमोदे श्री शिव अष्टोत्तर शतनामावलिः।